वयम् अनुमान प्रकरणे एव अवयवान् हेत्वाभासाश्च अधिकृत्य कांश्चन विशेषान् उपपादयामः। अनुमानं द्विविधं, स्वार्थानुमानं परार्थानुमानम् इति तार्किकाः वदन्ति। परार्थानुमानं नाम यत्र वाक्यप्रयोगेण अन्यस्य परामर्शः जायते, परामर्शाच्च अनुमितिः भवति, तत्र परामर्शस्य परार्थानुमानम् इति नाम। एवं उदाहरणम् उक्तमस्ति तर्कसंग्रहादिषु। कश्चन पुरुषः वह्निधूमयोः व्याप्तिं गृहीत्वा पर्वते धूमं पश्यति। धूमदर्शनेन वह्नि व्याप्तिं सः स्मरति। तदनन्तरं परामर्शात् नाम वह्निव्याप्य धूमवान् पर्वतः इति परामर्शात् पर्वतः वह्निमान् इति अनुमिनोति। तद अनुमानं स्वार्थानुमानम् इति उच्यते। न्याय प्रयोग अनपेक्षम् अनुमानं स्वार्थानुमानम्। परार्थानुमानं नाम न्याय प्रयोग सापेक्षम अनुमानम्। न्यायो नाम पंचावयव आत्मक वाक्य समूहः। प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति पंच अवयवाः। तैः अवयवैः प्रयुक्तैः मध्यस्थस्य परामर्शः जायते, परामर्शेन अनुमितिं भवति। तत्र वादिद्वयं तिष्ठति। एको वादी वदति शब्दः अनित्यः इति वदति। अपरः वादी वदति शब्दः नित्यः इति वदति। एतद् वाक्यद्वयं शृणोति मध्यस्थः। अस्य विरुद्धार्थ प्रतिपादक वाक्यद्वयस्य विप्रतिपत्तिः इति नाम। अनया विप्रतिपत्त्या मध्यस्थस्य संशयो जायते। शब्दः अनित्यो वा नित्यो वा इति। तदनन्तरं सः वादिद्वये एकं वादिनं वदति शब्दः अनित्यः इति भवता उक्तं, भवता साधनीयं तत् इति। सः जिज्ञासा क्रमेण प्रतिज्ञादिकं वदति। कः अनित्यः इति जिज्ञासायां शब्दः अनित्यः इति वदति। कुतः? कृतकत्वात्। कथमस्य गमकत्वं? यः कृतकः सः अनित्यो दृष्टः यथा घटः। इदं तृतीयं वाक्यम् उदाहरणवाक्यम्। अनन्तरं तादृशः हेतुः अत्र अस्ति वा इति पृच्छति। तथा च अयम् इति वदति। तादृश हेतुमान् अयं पक्षः इति वदति। तदनन्तरं
निगमनवाक्यं भवति। तादृशस्य हेतोः अत्र सत्वात् पक्षः साध्यवान् इति निगमनं भवति। एतानि वाक्यानि पञ्चावयवाः इति कथ्यन्ते। अत्र ग्रन्थे तार्किकमतस्य अनुवादः कृतः। तत्र परार्थानुमानवाक्यं पञ्चावयवमिति तार्किकाः इति आरभ्य तत्र लक्षणानि उक्तानि सन्ति। एतानि सुलभानि मया अत्र किमपि नोच्यते। मीमांसकमतम् उच्यते। अत्र ब्रूमः प्रतिज्ञया निगमनं हेतुनोपनयस्तथा गत अर्थ इति कः कुर्यात् पञ्चावयवघोषणम् इति। तत्र पर्वतः वह्निमान् इति प्रतिज्ञा कृता। निगमनेपि पर्वतो वह्निमान् इति अस्ति। प्रतिज्ञया निगमनं गतार्थम्। धूमात् इत्युक्तौ अयं धूमः पर्वते अस्ति इति ज्ञायते। पर्वतः वह्निमान् धूमात् इत्युक्तौ धूमात् नाम धूमेन ज्ञाप्यः वह्निः अत्र अस्ति इत्यर्थः। एवञ्च धूमः पर्वते अस्ति इति ज्ञायते। उपनयवाक्यं किमर्थम् इति पृच्छति। अतः पञ्चावयवघोषणं न कर्तव्यम्। तत्र तस्मात् त्र्यवयवं ब्रूमः पौनरुक्त्या सह वयं तु पौनरुक्त्यं न सहेमहि। अतः उदाहरणपर्यन्तं वदामः अथवा उदाहरण उपनय निगमनानि वदामः। एते त्रयवयववादिनः इति। तत्र सौगताः अवयवद्वयमेव वदन्ति। यो धूमवान् सः अग्निमान् यथा महानसः। महानसः इति अस्मिन् पुस्तके प्रयुक्तमस्ति। महानसं पाकस्थानं महानसम् इति अमरकोशः। धूमवांश्च अयम् इत्येतावदुक्तौ तस्माद् अग्निमान् इति अर्थात् सिद्ध्यति। अतः उदाहरणम् उपनयश्च भवतु। ततः अग्निः सिद्ध्यत्येव इति वदन्ति सौगताः बौद्धाः। तदेवं पौनरुक्तेन तथाध्याहार दोषतः तर्क बौद्ध मते हित्वा वयं त्र्यवयवे स्थिताः। तर्कमते पञ्चावयवाः स्वीकृताः। तेषां मते पौनरुक्त्यं भवति। प्रतिज्ञया उक्तया सार्थक्ये सति निगमनं पुनरुक्तम्। हेतुः उक्तश्चेत् उपनयः पुनरुक्तः। हेतुमत्वं किल वक्तव्यम् उपनयेन। तत् हेतुवाक्येनैव ज्ञातं, द्वितीयवाक्येनैव ज्ञातम् इति तर्कमते दोषः। बौद्धमते कः दोषः? अध्याहार दोषः। उदाहरण उपनयश्च उच्यते तर्हि निगमनं स्वयमेव ज्ञायते इति उक्तम्। अर्थात् सिद्ध्यति इति। अर्थात् सिद्ध्यति नाम अध्याहार किल कर्तव्यः। अतः वयम् अवयवत्रयमेव स्वीकुर्मः इति। पर्वतः अग्निमान् धूमवत्वात् यः धूमवान् सः अग्निमान् यथा महानसम्। एवं वा वदतु। उदाहरणादिकं यो धूमवान् सः अग्निमान् यथा महानसं धूमवांश्च अयम् उपनयः। तस्माद् अग्निमान् निगमनम्। एवञ्च अवयवत्रयं यदि स्वीक्रियते तेनैव अलम् इति एतेषाम् आशयः। अत्र प्रतिज्ञाभासाः एवं हेत्वाभासाः इति
आभासद्वैविध्यम् उक्तम्। अत्र अवयवप्रयोगः इदानीन्तनकालेपि अत्यन्तम् अपेक्षितः। इदानीं न्यायालयेषु वादिनः स्वमतं प्रतिपादयन्ति। तत्र यः प्राड्विवाकः वर्तते, प्राट् चासो विवाकश्च प्राड्विवाकः इति संस्कृतपदं, सः तावत् यः न्यायाधीशः तस्य जिज्ञासानुसारं वदेत्। अयं यथेच्छं वदति चेत् सः न शृणुयात् इति स्थितिः भवद्भिः सर्वैरपि ज्ञायते। प्रतिज्ञा आभासाः भवन्ति। प्रतिज्ञा आभासाः इत्यस्य एकम् उदाहरणं तत्र उच्यते। प्रतिज्ञा नाम का? साध्येन साकं विशिष्टतया पक्षस्य वचनं। पर्वतः वह्निमान् इति वचनं प्रतिज्ञा। तत्र तद्रूप परिच्छेदः तद्विपरीत परिच्छेदः अन्यत्र अप्रसिद्धिः इति त्रयः अंशाः अस्माभिः ग्राह्याः चिन्तनीयाः। पूर्वं यः अंशः ज्ञातः तम् अंशं वदति चेत् किं भवति? तद्रूप परिच्छेदः। तदानीं सिद्धविशेषणः प्रतिज्ञाभासः। सिद्धो नाम प्रसिद्धः, विशेषणं साध्यं, तत् पूर्वमेव प्रसिद्धम् इति कृत्वा इदानीं प्रतिज्ञा क्रियते चेत् व्यर्थम्। कस्य प्रसिद्धं? मध्यस्थस्य। पर्वते वह्निः प्रसिद्धश्चेत् पर्वतो वह्निमान् इति तस्य सविधे प्रतिज्ञा क्रियते चेत् दोषः भवति। विपरीत परिच्छेदः कुत्र भवति? बाधित विशेषणस्थले भवति। पर्वतः वन्यभाववान् इति प्रतिज्ञा क्रियते चेत् पर्वतः वन्यमत्वेन परिच्छिन्नश्चेत् निर्णीतश्चेत् पर्वतः वन्यभाववान् इति प्रतिज्ञा बाधित विशेषणः प्रतिज्ञाभासः। अप्रसिद्ध विशेषणं भवति। कुत्रचित् विशेषणम् अप्रसिद्धं भवति। कथम् इति चेत् यः ईश्वरं नाङ्गीकरोति तस्य सविधे गत्वा वेदाः सर्वज्ञकर्तृकाः इति साध्यते चेत् तस्य मते सर्वज्ञः कश्चन नास्त्येव। तर्हि सर्वज्ञकर्तृकत्वरूप विशेषणम् अप्रसिद्धम् इति कृत्वा वेदाः सर्वज्ञकर्तृकाः इति उक्तौ अप्रसिद्ध विशेषणत्वं दूषणं भवति। एतत् तृतीयमपि पक्षाभासपदेन उच्यते, प्रतिज्ञाभासाः एव। एतत् तृतीयमपि भवति। अनुमान बाधः, प्रत्यक्ष बाधः, शब्द बाधः इति अपि बाधाः भवन्ति। प्रत्यक्ष बाधः, अनुमान बाधः, शब्द बाधः, उपमान बाधः, अर्थापत्ति बाधः, अनुपलम्भ बाधश्च इति प्रतिज्ञादोषाः भवन्ति। पश्यन्तु, वह्निः अनुष्णः इति साध्यते चेत्, इति प्रतिज्ञा क्रियते चेत् अनुष्णत्वं प्रत्यक्षेण बाधितम्।
प्रत्यक्ष बाधः मनः इन्द्रियं न भवति इति कश्चन साधयति चेत् तत्र अनुमानेन बाधः येन येन अनुमानेन मनः सिद्ध्यति तेन अनुमानेन मनः इन्द्रियत्वेनैव सिद्ध्यति साक्षात्कारे सुखादीनां करणं मन उच्यते इति हि वदन्ति। अतः मनः येन अनुमानेन सिद्ध्यति तेन अनुमानेन मनसः इन्द्रियत्वमपि सिद्ध्यति। एवञ्च मनः इन्द्रियं न भवति इति यदि साध्यते तदानीम् अनुमानेन बाधः। शाब्दबोधेन बाधः भवति। यागादयः स्वर्गसाधनं न भवन्ति इति कश्चन साधयितुम् इच्छति। यागादीनां स्वर्गसाधनत्वाभावं साधयितुम् इच्छति। तत्र कः बाधः? शाब्दबाधः भवति। कथं? शब्दो नाम प्रकृते वेदः। वेदे यजेत स्वर्गकामः इति पठितं। स्वर्गसाधनत्वं तत्र वेदेन ज्ञायते। स्वर्गसाधनत्वस्य यः शाब्दबोधः तेन शाब्दबोधेन बाधो भवति। अस्य अनुमानस्य प्रतिज्ञायाः अपि बाधः। अयमपि प्रतिज्ञाभासः। गौः गवयसदृशः न भवति प्राणित्वात् इत्युक्तौ गौः गोसदृशः रक्षन्तव्यम्। गौः गवयसदृशः न भवति इति उच्यते चेत् एतत् सदृशी मदीया गौः इति उपमित्या बाधः भवति। एतत् सदृशी नाम इयं या गवयव्यक्तिः भवति तत् सदृशी मदीया गौः इति उपमितेः आकारः एतेषां मते तया उपमित्या गौः गवयसदृशो न भवति इति अनुमानस्य बाधो भवति। प्रतिज्ञायाः अपि बाधः। देवदत्तः बहिः नास्ति तत्र अदृश्यमानत्वात्, तत्र नाम गृहे अदृश्यमानत्वात् इति कश्चन वदति चेत् अस्माभिः अर्थापत्य बहिस्सत्वं ज्ञात्वा बाधः ज्ञायते। बहिस्सत्वं ज्ञायते चेत् बहिरभावः बाधितः, बहिरभावः बाधितो भवति। अयं बाधः अर्थापत्या बाधः। वायुः रूपवान् द्रव्यत्वात् पृथिवीवत् इत्यत्र अनुपलम्भ बाधः। वायौ रूपम् अनुपलब्धम्। अनया अनुपलब्ध्या वायो रूपवत्वं बाधितं भवति इति। तत्र यावज्जीवम् अहं मौनी इत्युक्तौ सोक्तिबाधः। यावज्जीवम् अहं मौनी, जीवनं यावत् अहं मौनी, तत्र जीवनव्यापकं मौनम् उच्यते। कदाचित् जीवने मौनम् अयं त्यजति चेत् कदा त्यजति? एवं वदन्नेव त्यजति। एवं वदन्नेव अयं पुरुषः त्यजति। अतः सोक्तिबाधः दोषः। एवं अन्येपि प्रतिज्ञाभासाः वर्तन्ते। कथम् इति चेत् इन्दुः चन्द्र इति शब्देन न वक्तव्यः इत्युक्तौ लोकविरोधः भवति इति द्रष्टव्यम्। इतः परं हेत्वाभासः वक्तव्यः। अत्र हेत्वाभासेषु विशेषः वर्तते मीमांसकमते। तत् पश्यामः।
तत्र नैयायिकमते पञ्चहेत्वाभासः, वैशेषिकमते त्रयः हेत्वाभासः उक्ताः। एकोन 90 उत्तर 100 हेत्वाभासाः तात्पर्य टीकायां दृश्यन्ते, परन्तु सूत्रेषु पंचहेत्वाभासाः उक्ताः न्यायसूत्रेषु। अत्र असिद्धः, विरुद्धः, अनैकान्तिकः, असाधारणश्च इति चत्वारः हेत्वाभासाः उक्ताः सन्ति। असिद्धः, विरुद्धः, अनैकान्तिकः, असाधारणश्च इति चत्वारः हेत्वाभासाः उक्ताः। अत्र असिद्धः बहुविधः उक्तः शास्त्रदीपिकायाम् अन्यत्र च। अत्रापि उक्तमस्ति बुद्धः मोहरहितः सर्वज्ञत्वात् इति उच्यते। बुद्धः मोहरहितः सर्वज्ञत्वात् इति चेत् सर्वज्ञत्वं कुत्रचित् असिद्धं, कुत्रापि सर्वज्ञत्वं नास्ति। अतः तत्र स्वरूपासिद्धिर्दोषः। पश्यन्तु, नैयायिकमते स्वरूपासिद्धिर्नाम पक्षे हेत्वभावः। अत्र तु स्वरूपासिद्धिर्नाम स्वरूपस्य असिद्धिः। सर्वज्ञत्वात् इत्युक्तौ सर्वज्ञत्वस्य हेतोः असिद्धिः। अद्वैतसिद्धावपि एतादृश स्वरूपसिद्धिः कुत्रचित् अंगीकृता वर्तते। यतः मीमांसकमते स्वरूपासिद्धिर्नाम हेतु स्वरूपस्य असिद्धिः। सर्वज्ञत्वं कुत्र सिद्धं, कुत्रापि सर्वज्ञत्वं नास्ति इति। तत्र विशेषणासिद्धिः विशेष्यासिद्धिः इति भिदा वर्तते प्रकृते। बुद्धः धर्मोपदेष्टा सर्वज्ञत्वे सति शरीरित्वात् इत्युक्तौ विशेषणस्य सर्वज्ञत्वस्य असिद्धिः। शरीरित्वे सति सर्वज्ञत्वात् इत्युक्तौ विशेष्यस्य सर्वज्ञत्वस्य असिद्धिः। अत्र किं भवति, बुद्धः सर्वज्ञः, बुद्धः चक्षुषा सर्वं पश्यति इत्यादिकं धर्मकीर्तिना उक्तं न्यायबिन्दौ। अतएव सर्वज्ञः सुगतो बुद्धः इति कोशः वर्तते। बुद्धस्य सर्वज्ञत्वं ते स्वीकुर्वन्ति, मीमांसकास्तु कस्यापि सर्वज्ञत्वं न स्वीकुर्वन्ति इति भेदः। व्याप्तिः नास्ति चेत् व्याप्यत्वा सिद्धिः। क्रतुहिंसा अधर्मः, हिंसात्वात् इत्युच्यते चेत् तत्र अस्माभिः पूर्वमेव उपाधि प्रकरणे उक्तमस्ति क्रतुहिंसा। क्रतुहिंसा अधर्मो न भवति इत्युक्तं। तत्र सोपाधिकत्वं भवति इति कृत्वा व्याप्तिः न भवति, व्याप्तिः न भवति। पक्षः अप्रसिद्धश्चेत् आश्रयासिद्धिः गगनारविन्दं सुरभि कुसुमत्वात् इति उच्यते किल। तत्र गगनारविन्दम् इति पक्षः नास्त्येव, अतः पक्षाप्रसिद्धिः। संबन्धासिद्धिः इति काचन असिद्धिः वर्तते। शब्दः अनित्यः चाक्षुषत्वात् इत्यत्र चाक्षुषत्वं प्रसिद्धं, घटपटादिषु चाक्षुषत्वं प्रसिद्धं, परन्तु तत् चाक्षुषत्वं शब्दे पक्षे असंबद्धम्। इदं तु संबद्धा सिद्धिः इति उच्यते। संबंधा सिद्धिः इति उच्यते। नैयायिकमते स्वरूपा सिद्धिः इति उच्यते। भागा सिद्धिः इति स्वरूपा सिद्धि प्रभेदः। भागा सिद्धिः पक्ष एकदेशे हेतुर्नास्ति चेत् भागा सिद्धिः। पश्यन्तु, वेदाः पौरुषेयाः उपाख्यानात्मकत्वात् इति उच्यते। वेदाः पौरुषेयाः उपाख्यानस्वरूपत्वात् इति उच्यते। सर्वेषु वेदेषु उपाख्यानरूपत्वम् अस्ति वा? नास्ति किल। उपनिषत्सु तत्र तत्र उपाख्यानानि
दृश्यन्ते सर्वेषु वेदेषु उपाख्यान रूपत्वम् अस्ति वा सामवेदे अस्ति वा नास्ति एवं ऋक्षु उपाख्यान रूपत्वम् अस्ति वा नास्ति तत्रापि विशेषणस्य पक्षसम्बन्धः नास्ति कुत्रचित् विशेष्यस्य पक्षसम्बन्धः नास्ति इति गगनं पक्षश्चेत् जन्यत्वे सति द्रव्यत्वं हेतुश्चेत् जन्यत्वरूप विशेषणस्य पक्षे अभावः द्रव्यत्वे सति जन्यत्वं तत्रैव हेतुर्भवति चेत् जन्यत्वरूप विशेष्यस्य अभावः इति तत्र उक्तमस्ति अनन्तरं व्यर्थ विशेषणा सिद्धः इति अस्ति व्यर्थं विशेषणं हेतौ भवति चेत् व्यर्थ विशेषणा सिद्धिः इत्युच्यते इदं तावत् नैयायिकैः व्याप्यत्वा सिद्धिः इत्युच्यते घटः अनित्यः कृतकत्वात् इत्येव वक्तुं शक्यते द्रव्यत्वे सति कृतकत्वात् इत्युक्तौ द्रव्यत्वमिति विशेषणं व्यर्थः कृतकत्वे सति द्रव्यत्वात् इत्युक्तौ द्रव्यत्वरूप विशेष्यं व्यर्थम् इति वर्तते अनन्तरं व्यधिकरणा सिद्धिः इत्यस्ति व्यधिकरणा सिद्धिर्नाम पक्षे हेतुः अस्ति इति प्रयोक्तव्यम् अन्यत्र हेतुः अस्ति इति प्रयुज्यते चेत् हेतुः व्यधिकरण असिद्धः इत्युच्यते घटः अनित्यः तद्गुणस्य कृतकत्वात् इत्युक्तौ कृतकत्वं तद्गुणे अस्ति चेत् घटस्य किं जातम् इयमेव असिद्धिः व्यधिकरणा सिद्धिः इति उच्यते व्यतिरेका सिद्धिः इत्यपि अस्ति संदिग्धा सिद्धिः इत्यपि अस्ति एवं व्याप्यत्वज्ञाना सिद्धः इत्यस्ति एतादृश विशेषाः असिद्ध प्रभेदाः भवन्ति बहु विस्तरः भवति तत्र पार्थसारथि मिश्रैः पञ्चधा असिद्धाः उक्ताः अत्र ग्रन्थे असिद्धि प्रभेदाः बहवः उक्ताः सन्ति तेषु पंचसु असिद्धिषु एताः असिद्धयः अंतर्गताः भवन्ति इतः परं विरुद्धः इति द्वितीयः हेत्वाभासः उच्यते स च बाधक इत्येवं वार्तिके व्यपदिश्यते विधा चासौ स्वरूपस्य विशेषस्य च बाधनात् तत्र बाधकः विरुद्धः इति भवति तस्य तार्किकैः यः पुनः वदामि तार्किकैः यः बाधकः इत्युच्यते स एव एतैः विरुद्धः इत्युच्यते तत्र साध्य स्वरूप बाधः साध्य विशेष बाधः इति द्वैविध्यम् उक्तम् पार्थसारथि मिश्रैः तत्र बहवः प्रभेदाः उक्ताः अनन्तरं तैरपि एते प्रभेदाः नापेक्षिताः इत्युक्तमस्ति अत्र प्रकरणे कश्चन विशेषः अस्मिन् ग्रन्थे दृश्यते शास्त्रदीपिकायामपि वर्तते तं विशेषमहं वदामि किम् उक्तम् अस्माभिः तत्र साध्य विपरीत बाधः साध्य पुनः वदामि साध्य स्वरूप बाधः साध्य विशेष बाधः इति द्वैविध्यम् उक्तम् विरुद्धो नाम कः साध्याभाव व्याप्तः विरुद्धः इति उच्यते तस्य विरुद्धस्य
बाधकः इति नाम। तत्र तार्किकैः बाधकः इति उच्यते किल, सः अन्यः। अत्र अस्माभिः विरुद्धः एव बाधकः इति उच्यते। साध्यैः तार्किकैः विरुद्धः इति यो हेत्वाभासः उच्यते सः अस्माभिः बाधकः इति उच्यते इति स्थितिः। तत्र उदाहरणं शब्दः नित्यः कृतकत्वात् इत्युक्तौ। पश्यतु, नित्यत्वाभाव व्याप्तं कृतकत्वं। कृतकत्वं नाम कृतिजन्यत्वं कार्यत्वम् इति यावत्। इदं विरुद्धं साध्याभाव व्याप्तं। साध्यं नित्यत्वं, साध्याभावः नित्यत्वाभावः। नित्यत्वाभाव व्याप्तम् इति अस्ति। यत्र यत्र कृतकत्वं तत्र नित्यत्व अभावे भवति इति तात्पर्यम्। अनन्तरं विरुद्धः भासः अयं तु अवश्यं ज्ञातव्यः हेत्वाभासः। मया पूर्वमेव उक्तम्, एतस्मिन् विषये तात्पर्यटीकातः आरभ्य सर्वेषु ग्रन्थेषु वर्तते। अस्मिन् ग्रन्थे अत्यन्तं सौलभ्येन निरूपणं कृतं वर्तते। विशेष विरोधः इति कश्चन दोषः। पश्यतु, साध्य विशेषस्य विपरीतेन विशेषेण व्याप्तः विशेष विरुद्धः। उदाहरणम् उच्यते, प्रसिद्धम् अनुमानं तार्किकैः उच्यते, क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इति उच्यते। ईश्वरानुमानम् इति अस्य नाम। क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इति इदम् अनुमानम्। अस्मिन् अनुमाने कश्चन अंशः इतरैः परीक्ष्यते, परिशील्यते। तत्र इदम् अनुमानं तार्किकाणाम् अत्यन्तं प्रसिद्धम् अनुमानम्। इदम् अनुमानम् अन्ये न स्वीकुर्वन्ति, मीमांसकाः न स्वीकुर्वन्ति, तत्र वेदान्तिनः न स्वीकुर्वन्ति, वेदान्तदेशिकाः खण्डयन्ति, अन्येपि आचार्याः खण्डयन्ति इदम् अनुमानम्। तत्र साध्य विशेषस्य विपरीतेन विशेषेण व्याप्तो हेतुः। पश्यतु, क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इति वदति नैयायिकः। सकर्तृकत्वं नाम कर्तृजन्यत्वम् इति मन्यताम्। तत्र कर्ता साध्यते। नैयायिकमते कीदृशः कर्ता साध्यते? अशरीरः कर्ता साध्यते, शरीररहितः कर्ता साध्यते। नैयायिकमते ईश्वरस्य शरीरं नास्ति। अत्र प्रश्नः, भवता साध्यमानः विशेषः अशरीरः कर्ता, शरीरादिमद्भिन्न कर्तृकत्वं साध्यते, शरीरादिमद्भिन्न कर्तृकत्वं साध्यते भवता। परंतु दृष्टान्तः कः उक्तः? घटवत् इति घटः दृष्टान्तः कृतः। घटे दृष्टान्ते यः कर्ता भवति, घटे दृष्टान्ते यः कर्ता भवति सः कर्ता शरीरी दृश्यते। कुलालादिः सशरीरः एव भवति। तर्हि पश्यतु, साध्य विशेषो नाम अशरीरत्वम् अथवा अशरीर कर्तृकत्वं। तद्विपरीतं भवति सशरीर कर्तृकत्वं। सशरीर कर्तृकत्वं व्याप्यं हि कार्यत्वं दृश्यते।
यत्र यत्र कार्यत्वं तत्र तत्र सशरीरकर्तृकत्वमेव दृश्यते। एवञ्च सशरीरकर्तृकत्वमेव गृह्यते, सशरीरकर्तृमेव दृश्यते इति कृत्वा अयं विशेषविरोधः। अत्र साध्यस्य क्षित्यादिकर्तुः अशरीरत्वं नाम विशेषः। तस्य विपरीतेन शरीरीत्वरूपेण विशेषेण व्याप्तं घटादिषु कार्यत्वं। शरीरीत्वरूपविशेषेण शरीरीकर्तृकत्वेन रूपेण विशेषेण व्याप्तं व्याप्यं घटादिषु कार्यत्वम् इष्टम्। एवञ्च अशरीरित्वस्य बाधकं भवति। नाम सशरीरकर्तृकत्वं व्याप्यं कार्यत्वम् इति ज्ञानं भवति चेत् अशरीरित्वं भगवतः न सेत्स्यति। न सेत्स्यति चेत् का हानि? अस्तु, भगवतः अशरीरत्वं न भवतु, का हानि? नैयायिकमते कर्ता भवतु इति चेत् अशरीरित्वबाधे च कर्तृमत्तापि बाध्यते। भगवतः अशरीरत्वं नास्ति इति यदि वदामः तर्हि क्षित्यादेः कर्तृमत्वमपि बाध्यते। कुतः? क्षित्यादीनां कर्ता तु सशरीरः अस्माभिः न दृश्यते। अत एव नैयायिकः क्षित्यादीनां कर्ता अशरीरः सिद्ध्यति इति वदन्ति। यदि कर्तुः अशरीरत्वं न सिद्ध्यति, यदि कर्तुः अशरीरत्वं न सिद्ध्यति तर्हि क्षित्यादीनां, यदि कर्तुः अशरीरत्वं न सिद्ध्यति तर्हि क्षित्यादीनां का हानिः? क्षित्यादीनां सकर्तृकत्वमेव न सिद्ध्यति। यतः क्षित्यादीनां कर्ता सशरीरः केनापि न दृष्टः, तर्हि कर्तैव नास्ति इति फलिष्यति। प्रत्यक्षात् सशरीरत्व विशेषे बाधिते सति स्पष्टं वदति। प्रत्यक्षात् सशरीरत्वरूपः यो विशेषः सः बाधितश्चेत् अशरीरित्वमादाय स्थास्यामि इति कृतोद्यमा कर्तृमत्ता। एवञ्च अशरीरिकर्तृकत्वं भवता साध्यते। पश्यतु, क्षित्यादिषु प्रत्यक्षात्, पुनः वदामि, क्षित्यादिषु कर्ता अस्माभिः अनुमातव्यः। तस्य कर्तुः सशरीरत्वं प्रत्यक्षबाधितं। तर्हि अशरीरत्वं भवता वक्तव्यम्। अशरीरत्वं यदि कर्तुर्नोच्यते तर्हि क्षित्यादीनां सकर्तृकत्वमेव वक्तुं न शक्यते। परन्तु तत्र विशेषविरोधः वर्तते। अशरीरत्वाभाव व्याप्य कार्यत्वज्ञानं वर्तते। कार्यत्वम् अशरीरत्वाभाव रूपं यत् सशरीरत्वं तद्व्याप्यम् इति ज्ञानम् अस्ति चेत् कथम् अशरीरत्वं तत्र साधयितुं शक्यते? इदम् अवगतं वा? पुनः वदामि, क्षित्यादिषु सकर्तृकत्वं साधनीयं। सः कर्ता सशरीरो वा अशरीरो वा। सशरीरश्चेत् न दृश्यते, प्रत्यक्षबाधितं। परिशेषात् अशरीरत्वं वक्तव्यम्। अशरीरः कर्ता तु विशेषविरोधेन बाधितः। यत्र यत्र कार्यत्वं तत्र अशरीरत्वाभावः इति अस्माभिः दृष्टमस्ति। इदं कुतः मया शनैः शनैः उक्तमिति चेत् ईश्वरानुमानस्य खण्डनं बहु क्रियते अन्यैः। तत्र प्रधानखण्डनम् इदमेव, विशेषविरोधः इति। इत्थं साध्यविरोधित्वात् एष दूषणमेव न।
एषः विशेषविरोधः दूषणमेव भवति साध्यनिरोधित्वात् साध्यस्य विरोधित्वात् साध्यविषयकज्ञानम् एतज्ज्ञानं प्रतिबध्नाति साध्यज्ञानस्य प्रतिबन्धकं भवति विशेषविरोधज्ञानम् इति कृत्वा साध्यनिरोधित्वं साध्यम् अशरीरकर्तृकत्वं तस्य ज्ञानस्य तज्ज्ञानस्य अशरीरकर्तृकत्वाभावव्याप्यं कार्यत्वम् इति ज्ञानं प्रतिबन्धकं भवति। इदं दूषणम् अज्ञात्वा तिष्ठन्ति तार्किकाः। तेभ्यः अयम् अंजलिः। अंजलि शब्दः पुल्लिंग शब्दः वर्तते। दौयुतावंजलिः पुमान् इति कोशः। तत्र तार्किकेभ्यः अयम् अंजलिः नाम तत्र अंजलि शब्दः परिहासाय भवति, अतः त्यागः इत्यर्थः। नमः नमः पर्यायः अत्र अंजलि शब्दः। नमः शब्दस्य त्यागोपि अर्थः। नमः शब्दस्य त्यागोपि अर्थः। अर्घ्यं नमः इत्यत्र तथा उक्तमस्ति। अस्तु, तत्र किम् अनेन ग्रन्थकारेण उक्तम्? अयम् ईश्वरं निषेधति वा इति चेत् ईश्वरं निषेधति वा न निषेधति वा इति स्पष्टम् अनेन नोक्तम्। परन्तु एवम् अनुमानेन ईश्वर साधनं तार्किकाः चिकीर्षन्ति, तत् अयुक्तम् इति वदति। तावदेव अस्माभिः अत्र ज्ञातव्यम्। सव्यभिचारः इति अस्ति, अनैकान्तिकः सव्यभिचारः। तत्र विपक्षेपि वर्तमानः इति अस्य साधारणः इति नाम शब्दः अनित्यः प्रमेयत्वादित्युक्तौ विपक्षः निश्चित साध्य अभाववान् साध्याभाववत्वेन निश्चितः। कः भवति? साध्याभाववत्वेन निश्चितः आकाशः। अनित्यत्वं तत्र नास्ति, तत्रापि प्रमेयत्वम् अस्ति। विपक्षवृत्तित्वं संदिग्धं चेत् संदिग्ध अनैकान्तिकः इति उच्यते। इदं तु नवीन नैयायिकमते नास्ति, प्राचीन नैयायिकमते वर्तते। सर्वे भावाः क्षणिकाः सत्वात्। सत्वं नाम अर्थक्रियाकारित्वम् इति एकः अर्थः। कुत्रचित् सत्वात् अर्थक्रियाकारित्वात् वा इति लिख्यते, तदानीम् अर्थक्रियाकारित्वम् अन्यत्। अर्थक्रिया नाम प्रवृत्तिः, प्रवृत्तिकरत्वात् इत्यर्थः। तत्र सत्वात् इत्यस्य कालसम्बन्धित्वात् इत्यर्थः। सत्वं कालसम्बन्धित्वम् अथवा प्रमाणसिद्धत्वम् इति वा भवतु। तत्र विपक्षवृत्तिः शङ्किता भवति। भावाः क्षणिकाः, सर्वे भावाः क्षणिकाः। सत्वादित्यत्र सत्वं तावत् अक्षणिकत्वेपि भवितुमर्हति। अक्षणिकत्वेपि क्षणिकत्वं यत्र अस्ति तत्रापि सत्वं भवति, क्षणिकत्वं यत्र नास्ति तत्रापि सत्वं भवितुमर्हति। कुतः शङ्का इत्युच्यते? बौद्धमते क्षणिकभिन्नं वस्तु नास्ति। बौद्धमते क्षणिकभिन्नं वस्तु नास्ति, अन्येषां मते क्षणिकभिन्नं वस्तु भवत्येव। अन्येषां मते क्षणिकभिन्नं वस्तु भवत्येव। अत एव किम् उक्तमस्ति? शङ्कितम् इत्युक्तं। संदिग्ध व्यभिचारः, संदिग्ध अनैकान्तिकः इत्युक्तम्। अनन्तरं पक्षमात्रे यो हेतुः वर्तते। सपक्षस्तु अस्ति परन्तु सपक्षे नास्ति, पक्षमात्रे यो हेतुः वर्तते सः असाधारणः। भूः नित्या गन्धवत्वात्। इदं प्रसिद्धमनुमानं पृथिवी नित्या गन्धवत्वात् इत्युच्यते। तत्र गन्धवत्वं पृथिव्यामेव वर्तते, पक्षे एव वर्तते। साध्यं नित्यत्वं। नित्यत्व आश्रयेषु आकाशादिषु गन्धवत्वं तु नास्ति।
सपक्षः अस्ति चेदपि तत्र गन्धवत्वं नास्ति इति। असाधारणोऽपि अनैकान्तिक इति नैयायिकाः वदन्ति। एते ग्रन्थकाराः साधारणः एव सव्यभिचारः, असाधारणः सव्यभिचारः न इति असिद्धः उक्तः, विरुद्धः उक्तः, अनेकान्तिकः उक्तः। इतः परं तार्किकेण उक्तः कश्चन हेत्वाभासः प्रकरणसमः इति अस्ति। कालात्ययापदिष्टः इति कश्चन वर्तते। तत्र प्रकरणसमो नाम सव्यभिचारः। सव्यभिचारस्य क्षन्तव्यं सत्प्रतिपक्षस्य प्रकरणसमः इति नाम। केनचित् हेतुना पक्षे साध्यः साध्यते चेत् हेत्वन्तरेण पक्षे साध्याभावः साध्यते चेत् सत्प्रतिपक्षः सन् प्रतिपक्षः यस्य सः प्रतिपक्षो नाम साध्याभाव साधकः हेतुः इति। कालात्ययापदिष्टः नाम बाधितः, बाधितो हेतुः कालात्ययापदिष्टः इति नवीनग्रन्थेषु वर्तते। तत्र कालात्ययापदिष्टः कालातीतः इति न्यायसूत्रं सूत्रकारः कालात्ययापदिष्टः इति शब्दं प्रयुक्तवान्। नवीननैयायिकास्तावत् कालात्ययापदिष्ट इति स्थाने बाधित इति पदं प्रयुञ्जते। पश्यतु, वह्निः अनुष्णः कृतकत्वात् इति वदति, तत्र अनुष्णत्वं बाधितं। वह्नौ तु उष्णत्वमेव वर्तते, अनुष्णत्वं नास्ति इति नवीनानाम् आशयः। परन्तु प्राचीनाः वात्स्यायन प्रभृतयः कालात्ययापदिष्ट शब्देन अन्यथा व्याचक्षते, शब्दम् अन्यथा व्याचक्षते। कथम् इति चेत् तत्र वर्तते कालात्ययापदिष्ट कालातीतः इति सूत्रव्याख्याने हेतुः साध्यस्य कालम् अत्येति इति लिखितं न्यायभाष्ये। हेतु साध्यस्य कालम् अत्येति इति लिखितम्। उदाहरणम् उक्तमस्ति, पश्यन्तु। शब्दः नित्यः, संयोग व्यङ्ग्यत्वात् इति उदाहरणं मीमांसकानाम् अनुमानमिदं। शब्दः नित्यः, संयोग व्यङ्ग्यत्वम् अस्ति किल, तत्र संयोगेन अभिव्यज्यते शब्दः। भेरी दंड संयोगेन शब्दः अभिव्यज्यते, अतः शब्दो नित्यः इति मीमांसकेन उक्तं। तत्र भाष्यकारः वदति व्यङ्ग्यो हि शब्दः व्यञ्जक कालम् अत्येति। कालात्ययोपदिष्टः, कालात्यय अपदिष्टः। अपदिष्टो नाम हेतुः, कालात्यये सति अपदिष्टः अयं हेतुः। कथम् इति चेत् दीपः व्यञ्जकः, दीपस्य व्यञ्जकस्य कालं व्यङ्ग्यः घटादिः नात्येति, व्यङ्ग्यः घटादिः नात्येति। परन्तु भेरीदंड संयोगस्य व्यञ्जकत्वे, व्यञ्जकस्य भेरीदंड संयोगस्य कालं व्यङ्ग्यः शब्दः अत्येति। तत्संयोग अनन्तरमपि शब्दः श्रूयते किल इति रीत्या कालात्ययापदिष्ट शब्दार्थः न्यायभाष्ये उक्तः। अयं तु अपूर्वः विषयः। नवीनास्तावत् कालात्ययापदिष्टो नाम बाधितः इति लिखन्ति। तत्र केचन नैयायिकाः किं कुर्वन्ति, कालात्ययापदिष्ट इति शब्दः मुक्तावल्यां प्रयुक्तः, कारिकायां प्रयुक्तः इति मन्ये। कालात्ययापदिष्टश्च हेत्वाभासश्च पंचधा इति अस्ति इति मन्ये। तत्र कालात्ययापदिष्टः इति शब्दः प्रयुक्तः। अयं शब्दः नवीनमते कथं सङ्गच्छति इति चेत् एतैः अन्यद् उदाहरणम् उक्तम्। उत्पत्तिकालावच्छिन्नो घटः गन्धवान् इत्यत्र
उत्पत्ति काले गन्धः न भवति किल उत्पन्नं द्रव्यं क्षणम् अगुणम् अक्रियञ्च तिष्ठति इति वदन्ति तत्र उत्पत्ति कालम् अत्येति साध्यम् इति कृत्वा तत्र कालात्यये सति अपदिष्टः हेतुः नाम साध्यस्य काले अतीते सति साध्यस्य कालाभावे सति तत्र उक्तः हेतुः पृथ्वीत्वरूप हेतुः कालात्ययापदिष्टः इति व्याचक्षते अस्तु तत्र पंचधा हेत्वाभासः पठितः न्यायसूत्रकारेण विरुद्धा सिद्ध संदिग्धम अलिंगम काश्यपो ब्रवीत् इति विरुद्धः असिद्धः संदिग्धश्च अनपदेशः इति सूत्रानुसारेण वैशेषिकाः त्रयो हेत्वाभासः इति वदन्ति केचन अप्रयोजकोपि हेत्वाभासः इति वदन्ति षष्ठः हेत्वाभासः परन्तु न्यायकुसुमाञ्जलौ अप्रयोजकः व्याप्यत्वा सिद्धः इत्युक्तम् अन्ये केचित् अनध्यवसितः षष्ठः इति वदन्ति भासर्वज्ञादयः न्यायभूषणकारः भासर्वज्ञः इति सः अनध्यवसितः इति हेत्वाभासमन्यं वदति प्रकरणसमः इत्यत्र सत्प्रतिपक्षः इति नामकरणं नवीनैः कृतम् इत्युक्तं किल तत्र हेत्वोः स्थापना हेतोः प्रतिहेतोश्च तुल्यबलत्वे भवति कथं तु उभयोः तुल्यबलत्वं भवति एकस्मिन् पक्षे साध्यसाधकं हेतुः साध्यसाधकं लिङ्गं साध्याभावसाधकं लिङ्गम् इति उभयोरपि समबलं कथं भवितुमर्हति इति प्रश्ने सति वस्तुतः समबलं नास्ति तयोः बलाबलं न ज्ञातम् इत्यर्थः एवं विरुद्धा व्यभिचारित्वम् इति एकं वर्तते तत् मीमांसाकग्रन्थे एव वर्तते तन्मात्रम् अहं वदामि यद्यपि हेत्वाभासे वक्तव्या बहवः सन्ति तत्र विरुद्धा व्यभिचारित्वम् इति वर्तते किं नाम विरुद्धा व्यभिचारित्वम् इति चेत् सप्रतिपक्षस्य अवान्तर विभागः सः एकेनैव हेतुना प्रतिकूल साधने विरुद्धा व्यभिचारी भवति क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवति इत्युक्तम् तत्र कार्यत्व हेतुनैव अस्माभिः एवम् उच्यते क्षित्यादिकम् ईश्वरकर्तृकं न भवति कार्यत्वात् इति उच्यते येन हेतुना पक्षे भवता साध्यं साध्यते तेनैव हेतुना पक्षे साध्याभावः साध्यते चेत् विरुद्धा व्यभिचारी भवति सः हेतुः इति विरुद्धा व्यभिचारी शब्दस्य अर्थः तत्र विरुद्धत्वे सति अव्यभिचारित्वम् कार्यत्वं तावत् घटादिषु सकर्तृकत्वेन यथा व्याप्तं तथा ईश्वरकर्तृकत्वाभावेनापि व्याप्तम् अतः अव्यभिचरितम् ईश्वरकर्तृकत्वाभावेन कार्यत्वं व्याप्तम् भवति किल यत्र यत्र कार्यत्वं तत्र तत्र सकर्तृकत्वम् इति यथा उच्यते तथा यत्र यत्र कार्यत्वं तत्र तत्र ईश्वरकर्तृकत्वाभावः इत्यपि भवति अथ च अयं हेतुः विरुद्धः भवति ईश्वरकर्तृकत्वाभावः क्षन्तव्यं विरुद्धा व्यभिचारित्वं नाम अव्यभिचारित्वं मया उक्तं विरुद्धं प्रति अव्यभिचारित्वं इति एकः अर्थः
ईश्वर कर्तृकत्वाभावः विरुद्धः सकर्तृकत्व विरुद्धः तं प्रति अव्यभिचारी इति एकः अर्थः। अनन्तरम् एवमपि अर्थः ईश्वर कर्तृकत्वाभावः सकर्तृकत्व मुखेन ईश्वरं साधयतां तेषां विरुद्धः भवति। विरुद्धः भवति इति कृत्वा विरुद्धं प्रति अव्यभिचारित्वम् अयमेव अर्थः। द्वितीय अर्थः नास्ति, एकेव अर्थः। ईश्वर सकर्तृकत्वं प्रति विरुद्धः कर्तृकत्वाभावः तं प्रति कार्यत्वं व्याप्यं भवति। विरुद्धः व्यभिचारी हेतु सः एवं परोदितैरेव पक्ष हेतु निदर्शनैः। पश्यतु, परेण उदिताः पक्षादयः, पक्षः एक एव, कार्यत्वरूप हेतुरपि एक एव, निदर्शनं दृष्टान्तोपि एक एव। विरुद्ध साधने विरुद्धं प्रति अनेनैव हेतुना अस्मिन्नेव पक्षे अनेनैव दृष्टान्तेन यदि साधनं क्रियते तदानीं विरुद्धा व्यभिचारित्वं भवति इति। एवं तत्र ये केचन विशेषाः हेत्वाभासेषु सन्ति ते विशेषाः मया संगृह्य उक्ताः। एते हेत्वाभासाः वाद संदर्भे प्रयोक्तुं शक्यन्ते। भवता हेत्वाभासः उक्तः इति, भवता हेत्वाभासः उक्तः इति वाद संदर्भे वक्तुं शक्यते। मया उक्तं किल अनध्यवसितः हेत्वाभासः वर्तते इति। तत्र असाधारणः इति यो हेतुः उच्यते, भूः नित्य गन्धवत्वादिति, सः हेतुः असाधारणः, सः हेतुः असाधारणः भवति। सः हेतुः असाधारणः भवति। तमेव हेतुं भासर्वज्ञः अनध्यवसितः इति वदति। एवं दृष्टान्ताभासाः अपि वर्तन्ते। तत्र एतत् सर्वं तत्र विस्तरेण मया विस्तरः भवति इति कृत्वा त्यज्यते। साधर्म्य दृष्टान्तः, वैधर्म्य दृष्टान्तः, साधर्म्य दृष्टान्ते आभासः, वैधर्म्य दृष्टान्ते आभासः भवति इत्यादिकं द्रष्टव्यम्। अत्र अस्मिन् ग्रन्थे चिदानंद पंडितेन या रीतिः आश्रिता तां रीतिम् आश्रित्य उपपादनं कृतम् इति अन्ते निगमयति। अनुमान प्रपञ्चोऽयं बहुधोदितः चिदानन्दोक्तरीत्या तु मया एवं इह दर्शितः इति। अत्र एते अनुमान विषये केवल व्यतिरेकिणं नाङ्गीकुर्वन्ति। यतः केवल व्यतिरेकी हेतुः यत् कार्यं करोति तत्कार्यम् अर्थापत्या एतैः साध्यते। अर्थापत्या साध्यते। नैयायिकास्तु अर्थापत्तिम् अनङ्गीकुर्वाणः केवल व्यतिरेकिणं स्वीकुर्वन्ति। केवल व्यतिरेक स्थाने अर्थापत्तिः या स्वीक्रियते अर्थापत्तिः पंचम प्रमाणं भवति एतेषां पक्षे इति स्थितिः।